Please like and subscribe to Nisha's Classics and press the bell icon. हरि ओम प्रातस्मरामि युगकेलिरसाभिषिक्तं वृन्दावनं सुरमणीयमुदारवृक्षं सौरीप्रवाहव्रतमात्मगुणप्रकाशं युग्माङ्घ्रिरेणुकनिकाञ्चितसर्वसत्त्वं प्रातस्मरामि दधिघोषविनीतनिद्रम् निद्रावसानरमणीयमुखानुरागम् उन्निन्द्रपद्मनयनं नवनीरदाभं रुदानवद्यललनाञ्चितवामभागम् प्रातर्भजामि शयनोत्थितयुग्मरूपं सर्वेश्वरं सुखकरं रसिकेशभूपम् अन्योन्यकेलिरसचिन्नसखीदृगौघम् सख्यावृतं सुरतकाममनोहरं च प्रातर्भजे सुरतसारपयोधिचिह्नं गण्डस्थलेन नयनेन च सन्दधानौ रत्याद्यशेषशुभदौ समुपेतकामौ श्रीराधिकावरपुरन्दरपुण्यपुञ्जौ प्रातर्धरामि हृदयेन हृदिक्षणीयम् युग्मस्वरूपमनिशं सुमनोहरं च लावण्यधामललनाभिरुपेयमानम् उत्थाप्यमानमनुमेयमशेषवेशैः प्रातर्ब्रवीमि युगलावपि सोमराजौ राधामुकुन्दपशुपालसुतौ वरिष्ठौ गोविन्दचन्द्रवृषभानुसुतौ वरिष्ठौ सर्वेश्वरो स्वजनपालनतत्परेशो प्रातर्नमामि युगलाङ्घ्रिसरोजकोशम् अष्टाङ्गयुक्तवपुषा भवदुःखदारम् वृन्दावने सुवचरन्तमुदारचिह्नं लक्ष्म्यावरोजधृतकुङ्कुमरागपुष्टम् प्रातर्नमामि वृषभानुसुतापदाब्जम् नेत्रालिभिः परिणुतं व्रजसुन्दरीनां प्रेमातुरेण हरिणा सुविशारदेन श्रीमद्व्रजेशतनयेन सदाभिवन्द्यं सञ्चितनियमनुमृत्युमभीष्टदोहं संसारतापशमनं चरणं महार्हं नन्दात्मजस्य सततं मनसा गिरा च संसेवयामि वपुषा प्रणयेन रम्यम् प्रातस्तवमिमं पुण्यं प्रातरुत्थाय यः पठेत् सर्वकालं क्रियास्तस्य सफला स्युः सदा ध्रुवाः इति श्रीनिम्बार्काचार्यविरचितं श्रीकृष्णप्रातस्मरणस्तोत्रं सम्पूर्णम् अथ श्रीब्रह्मवैवर्तपुराणे नारायणकृतं श्रीकृष्णस्तोत्रम् नारायण उवाच वरं वरेण्यं वरदं वरार्हं वरकारणं कारणं कारणानां च कर्म तत्कर्म कारणं तपस्तत्फलदं शश्वत्तपस्वीशं च तापसं वन्दे नवघनश्यामं स्वात्मा रामं मनोहरं निष्कामं कामरूपं च कामघ्नं कामकारणं सर्वेश्वरं सर्वबीजरूपमनुत्तमं वेदरूपं वेदबीजं वेदोक्तफलदं फलं वेदज्ञं तद्विधानं च सर्ववेदविदां वरम् इत्युक्त्वा भक्तियुक्तश्च स उवास तदाज्ञया रत्नसिंहासने रम्ये पुरतः परमात्मनः नारायणकृतं स्तोत्रं यः पठेत् सुसमाहितः त्रिसन्ध्यं यः पठेन्नित्यं पापं तस्य न विद्यते पुत्रार्थी लभते पुत्रं भार्यार्थी लभते प्रियां भ्रष्टराज्यो लभेद्राज्यं धनं भ्रष्टधनो लभेत्
कारागारे विपद्ग्रस्तस्तोत्रेणानेन मुच्यते रोगात् प्रमुच्यते रोगी वर्ष श्रुत्वा च संयतः। इति श्रीब्रह्मवैवर्ते नारायणकृतं श्रीकृष्णस्तोत्रम्।